परानन्दरसात्मकेन त्वया समासादितभोगलीलाः आसीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्ष्यः निलीयते सौमयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधां तावदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहितेऽथ त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारम् हा च्यूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवणाविलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणीचकार त्वदात्मिकास्ता यमुनातटान्ते तवानुचक्रुः किल चेष्टितानि विचिन्त्य भूयोऽपि तथैव मानात् त्वया विमुक्तां ददृशुश्च राधाम् ततः समन्ता विपिने समन्तात् तमोवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुनातटान्ते हृशं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा सङ्कुलमानसानां प्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासिरयि मन्दहासी संदिग्ध